अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं कियत्पर्यन्तम् अभूत् 58 समाप्तम् इति 58 अभवत्। 58 समाप्तम्। ओके। भेदेन अवगृहीतौ द्वौ शब्दधर्मावबोधृतौ भेदकार्येषु हेतुत्वम् अविरोधेन गच्छतः इति कारिका इदानीं समाप्ता। तर्हि तत्र इदानीं विषयः अनुवर्तते। विषयः तु अस्माकम् अहं पूर्वमेकवारं भवतां स्मारणार्थं वदामि। कारिकायाः क्रमाङ्कः 58तः आरभ्य 69पर्यन्तं संरूपं शब्दस्य अशब्दसंज्ञा इति सूत्रानुसारं संज्ञासंज्ञसम्बन्धं प्रतिपादयति। 69 पर्यन्तम् एषः विषयः अग्रे गच्छेत्। तर्हि तदाधारेण तत्र प्रथमकारिका तत्र 58 आरब्धं भेदेन अवगृहीतौ तु शब्दधर्मावबोधृतौ भेदकार्येषु हेतुत्वम् अविरोधेन गच्छतः इति सः विषयः आगतः। द्वौ शब्दधर्मौ वस्तुतः ग्राह्यत्वं ग्राहकत्वं तद्बुद्ध्या अबोधृतौ बुद्ध्या भेदौ तत्र स्तः भेदेन अवगृहीतौ भवतः। तथापि भेदकार्येषु संज्ञासंज्ञी कार्येषु अविरोधेन विरोधेन विना हेतुत्वं गच्छतः कार्यकारित्वं भज्यते इति अहं पूर्वकारिकायाः विवरणं कृतवान्। संज्ञासंज्ञस्वरूपं संज्ञानन्तरं संज्ञी तयोः सम्बन्धः तयोः स्वरूपं कथं भवति इति विषये तत्र दृष्टान्तेन प्रतिपादयितुम् आरभते आचार्यः अग्रिमकारिकया। तत्र वृद्ध्यादयो यथा शब्दाः इति विषयः तत्र इदानीम् आरभते। एतदेव स्पष्टयति इति उक्तम्। एतदेव स्पष्टयति इत्युक्ते तस्य आशयः पूर्वोक्तविषयः एव इतोपि स्पष्टरूपेण पूर्वोक्तविषयः नाम संज्ञासंज्ञी स्वरूपविषयः। तं विषयम् एकं दृष्टान्तं स्वीकृत्य दृष्टान्तेन आचार्यः अत्र उपस्थापयति, संज्ञासंज्ञसम्बन्धम् उपस्थापयति इत्यर्थः। तत्र इदानीं पश्यामः, श्लोकं पठामः। श्लोकं पठित्वा अहं तस्य विवरणं करिष्यामि। तत्र श्लोकद्वयं मिलित्वा दत्तं, परन्तु एकैकं वयं पश्यामः। चिन्ता नास्ति। तदेकैकस्य वयं स्वतन्त्रम् अन्वयं कर्तुं शक्नुमः। स्वतन्त्रम् अन्वयं कर्तुं शक्नुमः इति कृत्वा तदेकैकं पश्यामः। वृद्ध्यादयो यथा शब्दा स्वरूपोपनिबन्धनाः आदैश् प्रत्यायितैः शब्दैः सम्बन्धं यान्ति संज्ञिभिः।
पुनरेकवारं वृद्ध्यादयो यथा शब्दा वृद्धादयो यथा शब्दा स्वरूपोपनिबन्धनाः स्वरूपोपनिबन्धनाः आदैश् प्रत्यायितैः शब्दैः आदैश्चायितैः शब्दैः सम्बन्धं यान्ति सप्तमिभिः सम्बन्धं यान्ति संज्ञिभिः। विषयः एवमस्ति। अन्वयं पश्यामः। वृद्ध्यादयः यथा शब्दाः स्वरूपोपनिबन्धनाः आदैश् प्रत्यायितैः शब्दैः सम्बन्धं यान्ति सप्तमिभिः इति सामान्यतः तत्र सम्पदच्छेदः तु स्पष्टः। अन्वयं पश्यामः। यथा वृद्ध्यादयः शब्दाः इदानीम् अत्र संज्ञासप्तमीसम्बन्धं दर्शयितुं व्याकरणस्य एकं सूत्रं स्वीकरोति। संज्ञासूत्रं वृद्धिरादैच् इति सूत्रं स्वीकरोति। वृद्धिरादैच् इत्यादि वयं यदा कौमुदीं पठामः तत्र संज्ञासूत्रेषु वयं पश्यामः एका संज्ञा भवति अपरा संज्ञा भवति। यदा उदाहरणं वृद्धिरादैच् इति वयं स्वीकुर्मः। वृद्धिः इति संज्ञा, आदैच् इति संज्ञा। अदेङ् गुणः अदेङ् इति तत्र एकं वैशिष्ट्यं नाम केवलं वृद्धिरादैच् इति सूत्रे एव वृद्धिशब्दः प्रथमं भवति, संज्ञा प्रथमम् अनन्तरं संज्ञा भवति। अन्यत्र सर्वत्र संज्ञा प्रथमं भवति, संज्ञा अनन्तरं भवति। भवन्तः सर्वत्र पश्यन्तु तदेकं कारणं। तद् मङ्गलाचरणं वृद्धिशब्देन कृतम् अष्टाध्यायी आचार्यः। तत्र अन्यत्र सर्वत्र यदा आदेङ् गुणः वा भवतु, सुप्तिङन्तं पदं वा भवतु, उच्चैरुदात्तः वा भवतु, नीचैरनु सर्वत्र सप्तमी प्रथमं भवति, प्रथमा भवति, अनन्तरं सप्तम्या द्वितीयोत्तरम्। वृद्धिरादैच् इति सूत्रे एव संज्ञा प्रथमं भवति, संज्ञा अनन्तरं भवति। तर्हि वृद्धि इति संज्ञा, आदैच् इति संज्ञा इति भवन्तः स्मरन्तु। तदेव तं विषयं स्वीकृत्य, तम् उदाहरणं स्वीकृत्य, दृष्टान्तं स्वीकृत्य आचार्यः प्रतिपादयति। यथा वृद्ध्यादयः, वृद्धि गुणः इत्यादयः, वृद्धि वा भवतु, गुणः वा भवतु, टी वा भवतु, घुसप्ञा वा भवतु, टिसप्ञा, सर्वाः पाणिनीयसंज्ञाः अष्टाध्यायी ग्रन्थे प्रतिपादिताः विवृताः संज्ञाः सर्वाः इति। तत्र वृद्ध्यादयः इत्यस्य सः अर्थः। वृद्धिरादैच् इत्यादौ यदा वृद्ध्यादैच् इत्यत्र वृद्धि, अदेङ् गुणः इत्यत्र गुणः, तत्र अजो अन्त्यादि अजो एतद् किं भवति, यदा कुसप्ञा भवति अथवा टिसप्ञा भवति, याः सुप्तिमन्तः वृद्ध्यादयः यथा वृद्ध्यादयः शब्दाः संज्ञाशब्दाः इति। एवं येन प्रकारेण यथा इति तत्र येन प्रकारेण वृद्ध्यादयः, वृद्धि गुण इत्यादयः संज्ञाशब्दाः स्वरूपोपनिबन्धनाः स्वं रूपं दर्शयित्वा अथवा स्वं रूपं बोधयन् इत्यर्थः। तदेव स्वरूपोपनिबन्धनाः सन्तः इति, सन्तः इति तत्र योजनीयं, सन्तः इति तत्र योजनीयं भवति। तदा अर्थस्य किञ्चिदपि स्पष्टता भवति। यथा वृद्ध्यादयः शब्दाः स्वरूपोपनिबन्धनाः सन्तः, अर्थात् ते शब्दाः स्वं रूपम् इत्युक्ते संज्ञा, स्वं रूपं नाम संज्ञा, स्वं रूपं बोधयन्तः सन्तः, बोधयन्तः सन्तः अर्थात् बोधयन्नेव, बहुवचने बोधयन्तः सन्तः किं भवति, अर्थात् स्वरूपबोधकाः सन्तः। वृद्धि इति स्वरूपं बोधयति, गुणः इति स्वरूपं बोधयति, ति इति स्वरूपं बोधयति, संज्ञां बोधयति। तेन सह किं बोधयति, आदिच् प्रत्यायैः शब्दैः संज्ञिभिः सम्बन्धं यान्ति इति। अर्थात् स्वं रूपं बोधयन् किं करोति, अर्थमपि बोधयति, अर्थमपि बोधयति। यथा वृद्धि इति स्वं रूपं बोधयति, तेन कारणेन यत्र यत्र वयं वृद्धि इति शृणुमः
वृद्धि का इति वै अस्माकम् अवगमनं भवति। तर्हि स्वं रूपमपि बोधयति, तेन सह किं बोधयति? आदैच् प्रत्यायितैः, प्रत्यायितैः इत्युक्ते सम्बन्धं, तादात्म्यम् इत्यर्थः। सम्बन्धं नाम सप्तभिः सम्बन्धं, तादात्म्यसम्बन्धं स्थापयति इत्यर्थः। इत्युक्ते ते शब्दाः किं किं कुर्वन्ति? ते स्वरूपोपनिबन्धनाः, सुबोधकाः सन्तः। तेन सह किं भवति? आदैच् इत्यादि बोधित आ, ऐ, औ इत्यादि शब्दैः सह या सप्नी भवति, ताभिः सप्निभिः सह सम्बन्धं यान्ति। वृद्धि आदैचिति सप्न्या सह सम्बन्धं यान्ति। तत्र विषयद्वयम् आगतं। तत्र वृद्धि इति स्वरूपस्यापि बोधनं भवति, अस्ति सप्नमपि बोधयति, सप्निनमपि बोधयति इत्यर्थः। सप्नमपि बोधयति। कुलगुरूणां दूरवाणी अस्ति, किञ्चित् अहम् इदानीम् अत्र म्यूट् करोमि। अनन्तरं वृद्ध्यादयः, तर्हि उक्तं स्पष्टमस्ति तत्। इदानीं विषयः स्पष्टः जातः। वृद्धि इति संज्ञा, आदैच् इति संज्ञी। यदा सः वृद्धि इति शब्दः स्वसंज्ञामपि बोधयति, तस्य संज्ञिनमपि बोधयति, आदैच् इति संज्ञिनमपि बोधयति इति। तत्र तादात्म्यसम्बन्धः भवति इति, भिन्नं नास्ति। तद् भिन्नमिति नास्ति। तादात्म्यं वृद्धिपद अभिन्न आदैच् इत्येवम् अर्थं प्राप्नोति। वृद्धिपद अभिन्न आदैच् इति। वृद्धि इस् इक्वल् टु आदैच्, वृद्धि समम् आदैच् इति। अर्थात् वृद्धि भिन्न आदैच् भिन्नम् इति नास्ति। वृद्धि पद अभिन्ना आदैचः इत्येवं सम्बन्धं प्राप्नुवन्ति इत्यर्थः। तर्हि तत्र अभेदरूपेण सम्बन्धः भवति। अभेदसम्बन्धः संज्ञासंज्ञिनोः अभेदसम्बन्धः तत्र अस्ति। अभेदसम्बन्धः इति तत्र उच्यते। अर्थात् आदैच् इति वृद्धिपदात् भिन्नः नास्ति। आदैच् इति वृद्धिपदात् भिन्नः नास्ति। अर्थात् वृद्धि इति संज्ञायाम् आदैच् इति तस्य रूपम् अस्ति एव। अर्थात् तत्र वृद्धि इति शब्दः स्वरूपं संज्ञां, तथैव आदैच् इति संज्ञिनं च बोधयति। परस्परं सम्बन्धं यान्ति इत्यर्थः संज्ञिभिः सह। तदेव अन्वयमुक्तं। यथा वृद्ध्यादयः शब्दाः स्वरूपोपनिबन्धनाः भवन्ति, स्वरूपोपनिबन्धनाः सन्तः इति। तदेव अहं तत्र सन्तः इति प्रयोगं कृतवान्। तत्र शत्रुप्रत्ययस्य प्रयोगः तस्मिन्नेव अर्थे कृतवान्। तद् एवं कुर्वन्नेव। अर्थात् स्वरूपोपनिबन्धनाः सन्तः किं भवति? आदैच् प्रत्यायितैः, आदैच् इति बोधकैः शब्दैः सप्निभिः। अर्थात् निबन्धनाः सन्तः सप्निभिः सम्बन्धं यान्ति, सप्निभिः सम्बन्धं यान्ति अथवा यान्ति। कीदृशार्थेन? आदैच् प्रत्यायितैः शब्दैः, आदैच् इत्यादि बोधकैः शब्दैः। कारणं वृद्धि इत्यस्य बोधकः आदैच् अस्ति। वृद्धि किं बोधयति? आदैच् इति तं बोधयति खलु। वृद्धि इति किं बोधयति? आदैच् बोधयति। आकारः, ऐकारः, औकारः इति बोधयति। तर्हि एवं तस्य अर्थः। तर्हि तत् संज्ञा कथं संज्ञिनं बोधयन्ति, अथवा संज्ञा कथं संज्ञा सह सम्बन्धं यान्ति इति विषये अत्र दृष्टान्तेन, तत्र दृष्टान्तेन प्रतिपादितवान् आचार्यः। वृद्धिरादैच् इत्यादौ यथा वृद्ध्यादयः शब्दाः संज्ञाः ते स्वरूपोपनिबन्धनाः, स्वरूपबोधकाः सन्तः इति। आदैच् प्रत्यायितैः, आदैच् शब्दबोधितैः आकारादिभिः शब्दैः सप्तमिभिः सम्बन्धं तादात्म्यं यान्ति
वृद्धिपदा भिन्ना आदैचित्येवं यान्ति इत्यर्थः। स्पष्टः अर्थः अस्ति। तेन वयम् अग्रे गन्तुं शक्नुमः इति अहं चिन्तयामि। एतमेकम् एकवारं पठामः, तदनन्तरं वयम् अग्निशब्देन सह कथं तत्र सम्बन्धः इति इदानीम् अग्रे प्रतिपादयति। वृद्ध्यादयो यथा शब्दा वृद्ध्यादयो यथा स्वरूपोपनिबन्धनाः स्वरूपोपनिबन्धनाः आदैश् प्रत्यायितैः शब्दैः अग्निश्रुत्यैः सम्बन्धम् अग्निशब्दाभिधेयया पुनरेकवारम् अग्निशब्दस्तथैवायम् अग्निशब्दनिबन्धनः अग्निश्रुत्यैः सम्बन्धम् अग्निशब्दाभिधेयया तत्र पदच्छेदं पश्यामः। एति अग्निश्रुतीति अग्निश्रुत्या एति सम्बन्धम् अग्निशब्दाभिधेयया इति पदच्छेदः। तत्र पुनरपि एकवारम् अग्निशब्दः तथैव अयम् अग्निशब्दनिबन्धनः अग्निश्रुत्या एति सम्बन्धम् तस्य अनुवर्तते अत्र। तेन कारणेन तथैव इति अत्र वृद्धिपदात् अभिन्नस्य आदेशप्रत्ययस्य येन प्रकारेण सम्बन्धः अस्ति तथैव इति पूर्वोक्तकारिकया सह एतस्य अन्वयः करणीयः तथा यथा वृद्ध्यादयः इति तथैव इति अत्र वृद्धिपदात् यद् अभिन्नम् आदेश प्रत्ययः सप्नी यथा भवति सम्बन्धः यथा भवति तथैव अयम् अग्निशब्दः इति अग्नेर्ठक् इति सूत्रं स्मरतु। अत्र अग्नेर्ठक् इति सूत्रं मनसि निधाय आचार्यः एतां कारिकाम् उपस्थापयति। पूर्वोक्तप्रकारेण अग्निशब्दः कुत्र अग्निशब्दः अग्नेर्ठक् इति सूत्रे अग्निशब्दः तदेकम् उपलक्षणम् अर्थात् सर्वशब्दानां ये शब्दाः उल्लिखिताः पाणिनीयेषु सूत्रेषु सर्वमत्र अग्नेर्ढक् इति उपलक्षणेन स्वीकर्तव्यम्। अग्नेर्ढक् इति उपलक्षणं केवलम् अग्नेर्ढक् इति सूत्रे एव अयं नियमः इति तथा नास्ति। अर्थात् तत्र सर्वसूत्राणां विषयेपि अयमेव नियमः। तदर्थं तेन कारणेन अग्नेर्ढक् इति अत्र उपलक्षणम् अस्मिन् सन्दर्भे। तर्हि पूर्वोक्तप्रकारेण अग्निशब्दः स्वरूपां संज्ञाम् एवमेवं तस्य सप्तमपि बोधयति इति वक्तुम् आरभते। अत्र अग्निशब्दः अग्नेर्ढक् इति सूत्रे इत्यादि सूत्रेषु अग्नेर्ढक् इत्यादि सूत्रेषु अग्न्यादिशब्दः स्वरूपां संज्ञां बोधयति
तेन सह तस्य या सप्नी भवति तामपि बोधयति। संज्ञा अर्थात् अशब्दः। तत्र सप्नी नाम शब्दं, तत्र संज्ञा नाम तत्र अग्निः इति शब्दः, अग्न्यादिशब्दः, न तु अग्निपदार्थः। तत्र अर्थः अग्निशब्दः अस्ति। तदेव इदानीं तस्मिन् विषये आचार्यः प्रतिपादयति। तर्हि तथैव इत्युक्ते पूर्वोक्तप्रकारेण अग्निर्ढक् इति सूत्रे यः अग्निशब्दः, अयम् अग्निशब्दः, अयम् अग्निशब्दः, तथैव अयम् अग्निशब्दः इति अन्वयः। तथैव अयम् अग्निशब्दः, अयम् अग्निशब्दः इत्युक्ते अग्निर्ढक् इति सूत्रे यः अग्निशब्दः सः, अग्निर्ढक् इति सूत्रे यः अग्निशब्दः सः अग्निशब्दनिबन्धनः, अर्थात् अग्निशब्द रूप स्वस्वरूपबोधकः। अग्निशब्दनिबन्धनः अर्थात् अग्नि संज्ञाबोधस्य निमित्तेन स्थित्वा, निमित्तरूपेण स्थित्वा तत्र अग्निशब्दः इति अग्निसंज्ञा, अग्निसंज्ञाबोधः भवति। तत्र अग्नि इति संज्ञा भवति, संज्ञा भवति। कारणं यदा प्रथमवारं वयम् उच्चामः वदामः सा तु संज्ञा भवति। अनन्तरं पुनः कं संज्ञिनं बोधयति, तत्रापि वदति सः अग्निशब्दाभिधेयाया इति। अर्थात् अग्निशब्दनिबन्धनः सन्, अग्निशब्दनिबन्धनः सन् अग्निशब्दाभिधेया अग्निश्रुत्या सह सम्बन्धं येति इति अन्वयः एवमस्ति। तथैव अयम् अग्निशब्दः अग्निशब्दनिबन्धनः सन् अग्निशब्दाभिधेया, अग्निशब्दाभिधेया इति इत्युक्ते अग्निशब्दबोध्यया ग्राह्यत्व शक्तिमत्या अग्निश्रुत्या अग्निशब्देन लक्ष्यस्थेन संबंधं तादात्म्यम् एति। पश्यतु, सूत्रे अग्निशब्दः अस्ति, लक्ष्ये अग्निशब्दः अस्ति। सूत्रं भिन्नं, लक्ष्यं भिन्नं। सूत्रे विद्यमानाद् अग्निशब्दाद् अग्निर्ढक् इति सूत्रेण प्रत्ययः न भवति। एवं चेत् सूत्रं न भवति, सूत्रमेव न भवति। कारण सूत्रे वर्तमानाद् अग्निशब्दः, सूत्रे वर्तमानाद् अग्निशब्दाद् ढक् प्रत्ययः भवति चेत् तर्हि कथं सूत्रं भवति? सूत्रस्थ अग्निशब्दः भिन्नः, सः संज्ञा। यत्र ढक् प्रत्ययः भवति सः अग्निशब्दः भिन्नः, तद् लक्ष्यस्थ अग्निशब्दः, तत्र सूत्रस्य प्रवृत्ति भवति। तर्हि अग्निशब्दः इदानीम् एकया दृष्ट्या त्रिधा भवति। सूत्रे उच्चार्यमाणः अग्निशब्दः एकः संज्ञा, तत्र विवक्षितः अर्थः अकारोत्तर गकारोत्तर नकारोत्तर इकारोत्तर विसर्गः इति अग्निः इति लक्ष्यस्थ अग्निशब्दः इति द्वयमस्ति एव। ओरिजिनल अग्नि इति अग्नि इति तत्र तस्य अत्र विवक्षा नास्ति। यदा अग्निपदार्थस्य विवक्षा नास्ति अत्र, यदा वयं लोके यदा अग्नि भवति तस्य अत्र विवक्षा नास्ति। अत्र केवलं विवक्षा द्वयं। किं किम्? अग्निः इति तत्र यदा वृद्धिसंज्ञायाः आदैच् संज्ञिनः च यः वृद्धिपदाभिन्न आदैच् इति बोधः भवति, वृद्धि तथा आदैच्, तत्र किं भवति? वृद्धपद अभिन्ना आदैच् वर्णाः इति बोधः यदा भवति, तद्वत् अग्नेर्ढक् इति सूत्रे या संज्ञा अग्निशब्दः, अनन्तरम् आग्नेय इति उदाहरणे अथवा लक्ष्ये या संज्ञी अग्निशब्दः, तयोः द्वयोः मध्ये सम्बन्धः अस्ति, तयोः द्वयोः मध्ये तादात्म्यम् अस्ति, तयोः द्वयोः मध्ये सम्बन्धः अस्ति इति।
अर्थात सूत्रस्थ अग्निशब्दस्य लक्ष्यस्थ आग्नेयः आग्नेय इत्यत्रत्य लक्ष्यस्थ अग्निशब्देन सह अग्नि इति आनुपूर्वी